सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। अधुना देशे सर्वत्र मशकानां पीडा अस्ति। ते च मशकाः जनानां रक्तं पिबन्तः, तेषु ज्वरादिरोगं जनयन्ति। मानवाः अपि तेषां विनाशार्थं बहून् उपायान् कुर्वन्ति। चपेटिकाभिः विषाक्तधूमैः वा बहवः मशकाः तैः मार्यन्ते। कदाचित् कश्चित् मशकः एवं चिन्तितवान्, ईदृश्यां स्थितौ अहं कति दिवसान् यावत् जीवितुं शक्नोमि। कदाचित् कस्यचित् चपेटिकया विषाक्तधूमेन वा मरणं प्राप्स्यामि। अतः जनानां मध्ये वासापेक्षया अरण्यवासः एव वरम् इति। एवं विचिन्त्य सः वनम् आगच्छत्। ततः सः मशकः वने वसन् वनवासीनां पशूनां रक्तं पीत्वा आनन्देन जीवति। परं तस्य कलबुद्धिः कदापि तं न त्यजति। विना कारणं सः कस्यचित् कर्णयोः कस्यचित् नासिकारन्ध्रे वा प्रविश्य तान् पशून् विचलितान् करोति। कोऽपि पशुः तस्य कामपि हानिं कर्तुम् असमर्थः, यतः पशूनां समीपे चपेटिका, विषाक्तधूमः, मशकारिः वा नासीत्। अतः पशवः तस्य अत्याचारेण अतीव सन्त्रस्ताः अभवन्। अनन्तरं सर्वे पशवः मिलित्वा मशकस्य अत्याचारविषये सिंहं निवेदितवन्तः। सिंहः अवदत्, अयि पशवः, मशकः पशूना सह क्षुद्रकीटः एव। तस्य शासनाय अहं किं करिष्यामि? भवन्तः गजस्य समीपं गच्छन्तु, तं निवेदयन्तु इति। पशवः गजं निवेदितवन्तः। गजः अवदत्, भवतु, भवन्तः गच्छन्तु, अहं नूनं किमपि करिष्यामि इति। एतत् श्रुत्वा पशवः आनन्देन गच्छन्तः परस्परम् अवदन्, एषः मशकः नूनं मरिष्यति इति। मशकः तत् श्रुत्वा तान् अवदत्, अरे मूर्खाः, गजः शरीरेण सबलोऽपि कौशलेन ऊनः, अतः सः सर्वदा सिंहात् पराजितः भवति। यत्र सिंहः स्वस्य असमर्थता प्रकाशयति तत्र गजः किं कर्तुं शक्नोति? अतः मम वचनं शृण्वन्तु, भवन्तः मां शरणम् आगच्छन्तु। प्रतिदिनं भवत्सु अन्यतमः मम रुधिरपिपासां पूरयतु, तदा अहम् अन्यान् न पीडयामि। मम उदरपूर्तिः भविष्यति, भवतां सुखावस्थानम् अपि भविष्यति इति। तत् श्रुत्वा शृगालः अवदत्, भवतु, भवान् प्रथमतः गजस्य कोपात् मुक्तः सन् आगच्छतु, ततः वयं भवतः उपदेशं गृहीष्यामः इति। मशकः तत् अङ्गीकृत्य ततः गजस्य समीपम् आगच्छत्। गजः निर्झरस्य पार्श्वे सुप्तः आसीत्। मशकः तस्य कर्णगह्वरं प्रविश्य सपति गजस्य निद्राभङ्गः जातः। मशकः तं दृष्टवान्, रक्तं च पीतवान्। गजः कथमपि मशकं निवारयितुं शक्तः न अभवत्। सः विचलितः भूत्वा मस्तकं चालयन् बृंहनम् अकरोत्। अत्रन्तरे मशकः तस्य कर्णात् बहिः आगत्य अवदत्, भोः गज, मम पराक्रमं दृष्टवान् किम्? अहम् आकरेण क्षुद्रः अपि भवतः अपि बलीयान् इति। गजः तत् अङ्गीकृत्य मौनेन अतिष्ठत्। ततः परं पशवः तत्र आगताः। तैः पृष्टः गजः स्वस्य अक्षमतां प्रकाशितवान्। तदा पशवः मशकम् अवदत्, भोः मशक, अस्माभिः ज्ञातं यत् अस्मिन् वने भवान् एव विलवत्तमः इति। अतः वयं भवतः आदेशं स्वीकुर्मः। अद्य प्रभृतिः प्रतिदिनम् एकैकः पशुः आगत्य भवते रक्तं दास्यति। भवान् अत्रैव लतागुल्पा परिपूर्णे कुञ्जे आनन्देन तिष्ठतु इति। भवान् उक्त्वा सर्वे गताः। तत्र गमनस्य प्रथमः पर्यायः कस्यचित् कच्छपस्य आसीत्। सः कच्छपः सावधानेन गत्वा लताकुञ्जस्य पुरतः स्थित्वा अवदत्, मशकमहाशय, अद्य मम पृष्ठे सुखम् उपविश्य यथेच्छं रक्तं पिबतु, अहमत्र शये इति। ततः सः हस्तपादोदरीदीन् भूमौ संलग्नान् कृत्वा शयनमकरोत्। मशकः कच्छपस्य पृष्ठोपरि उपविश्य दन्ताघातं कर्तुं प्रयत्नम् अकरोत्। परं तस्य दन्ताः कच्छपस्य पृष्ठं भेतुम् असमर्थाः अभवन्। मशकः अचिन्तयत्, एतादृशं सुदृढं शरीरं कुत्रापि न दृष्टं, कथम् अस्य रक्तं पश्यामि इति। तदा कच्छपः, भोः मशकभ्रातः, किमभवत्? कथं रक्तं न पिबति? मम पृष्ठमांसं भेत्तुम् असमर्थः किं भवान्?
भवतु, मम मुखमांसम् अतीव कोमलम्, अधुनाहं मुखम् उद्घाटयामि, भवान् मम मुखं प्रविश्य यथेच्छं रक्तं पिबतु इति उक्त्वा स्वमुखं विशालतया उद्घाट्य अत्तिष्ठत्। मशकः अतीव व्यग्रः सन् कच्छपस्य मुखं प्राविशत्। कच्छपः सद्यः एव मुखं पिधाय मशकम् उदराभ्यन्तरम् अगमयत्। अहङ्कारी मशकः उचितं दण्डनं प्राप्नोत्।